येना पवित्र्यवतो गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। महागणाधिपतये नमः। महासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। देवीं वादमेन्द्र देवासुतां विश्वरूपाहं पशवो वसन्ति दानो मन्त्रे च मूर्जन्धुहानां धेनुर्भागवस्मागवतिष्ठदैवं तदेव लग्नं तदिनं तदेव ताराफलं चन्द्रफलं तदैवाहं विद्याफलं दैवफलं तदैव लक्ष्मीपदे देङ्ग्रियं नमामि। अयं मुहूर्तसमुहूर्तोऽस्तु यश्रिभो नाम रूपाभ्यां या देवी सर्वमङ्गलाः योत्सस्वर्णादं सर्वदेवमङ्गलाः नामस्तेजां जयस्तेजां कृतस्तेजां प्राभवहां तेषामिन्दीवरस्यामोपदेष्टो जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरां गिरिरामं भोजो भोजनमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। शशिपुरन्दराभ्यां नमः। अरुन्धती वसिष्ठाभ्यां नमः। श्रीसीतारामाभ्यां नमः। राधाकृष्णाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो वेदविद्यो नमो नमः। प्रणम्या दैवीं गायत्री छन्दः प्राणायामे योगः। ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्वरं भूर्भुवस्वरं भूर्भुवस्वरं। श्रीगोविन्द गोविन्द गोविन्दः। आद्य श्रीगोतमहापुरुषस्य महाविष्णुराज्ञेय प्रवर्तमानस्य आद्य ब्राह्मणः द्वितीयप्रभाते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे एम्बोद्वीपे भरतवर्षे भरतखण्डे मेरुदक्षिणदिग्भागे श्रीहङ्कस्य उत्तरदिग्भागे कृष्णाकावेर्योर्गमस्तदेवता ब्राह्मण हरिहरगुरुचरण आलय स्वस्ति श्रीचान्द्रमाणेन चतुर्वादशतसंवत्सराणामध्ये श्रीरसोदरीः मङ्गलकरां क्रोधी नाम संवत्सरे दक्षिणायिने वर्षऋतोः श्रावणमासे कृष्णपक्षे वासरः वासरस्तोः दिनवासरयुक्तायां शुभनक्षत्राः शुभयोगशुभकर्णां एवं गणपतिमेषेण विशिष्टायां शुभदिनोः षष्ठम्यां शुभदिनोः शुभनक्षत्राः शुभयोगशुभकर्णजीवनविशिष्टायां यजमानस्य गोत्रोद्भवस्य बालगन्धगोत्रोद्भवस्य शेखरनामधेयस्य लक्ष्मीनाम्यः शिवकुमारनामधेयस्य ईश्वरनामधेयस्य सहकुटुम्बस्य सहकुटुम्बानां क्षेमस्थैर्य धैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं चिन्तित मनोरथ फलसिद्ध्यर्थं मम जन्मनक्षत्र वशातु नामनक्षत्र वशातु जन्मराशि वशातु नामराशि वशातु जन्मांश वशातु ये ग्रहाः अरिष्ट स्थानेषु अत्यंत आनुकूल्यता सिद्ध्यर्थं मम जातकरीत्या ग्रहदोष शत्रुपीड परिहारार्थं शनेश्वर ग्रह दोष पीड परिहारार्थं तैलाभिषेकम् अहं करिष्ये। अक्षन्तु मुन्दरवेक्षितम्। ओं श्रीः महागणागं कलशं गन्धाक्षतेन पुष्पेण भ्यश्चा कलशोपरि हस्तं विधायाः विडिपूर् विधायाहं कलशोपरि हस्तं विधायाः आकलशेः विधावदेः पवित्रेदेः शुद्धे यज्ञे च वर्तदेः कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रिताः मूले तत्रस्थितो ब्रह्मा मध्ये मातृनाश्रिताः मुक्षौ दोदाकरा सर्वे सप्तद्वीपा सुन्दराः ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अङ्घे चतुः सर्वे कलशां समाश्रिताः आयान्तु देवपूजार्थं दुर्दक्षकारकः सङ्घे जयमने जैवा गोदावरी सरस्वतीः नर्मदा सिन्धुकावेरी जलेऽस्मिन् सन्निधिं गुरोः आपो वायुदकं सर्वं विश्वा भूतान्यापप्राणाभावो वजमानवापो सम्राडापविराडापस्वराडापो ज्योतिरस्यापजोगस्यापदेवतापो आपसर्वमोर्पो सर्वं कलशोदकेनां पूजाद्रव्याणि तदं प्रोक्ष्याः देवम् आत्मानां तदं प्रोक्ष्य अपवित्रपवित्रो वा सर्वावस्थाङ्गतो विवां यस्महेत् पुण्डरीकाक्षं सहाभ्यान्तरशुचिः कलशदेवताभ्यो नमः। महागणाधिपतये नमः। महागणपतिस्मरणं च करिष्ये। ॐ गणानां त्वा गणपतिं भवामहे
महागणाधिपतये नमः गणानान्वा गणपतिं भवामहे कविं कवीनामुपस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनश्रन्मन्नोतिभिस्सेरसादनं महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि नमो भ्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते हस्तनं भवधराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीभरवरदमूर्तये नमो नमः महागणाधिपतये नमः आवाहयामि आसनं समर्पयामि तव पादारविन्दयोः बाध्यं समर्पयामि हस्तेषु अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि तपयामि दानं समर्पयामि आपोहिष्टावयो भवां सानवोर्ध्वे ददातुनां बहिरणाय चक्षुषे योपश्यवदमोरुतः तस्य भाजेते हनः उषधीरममादरः तस्माहारङ्गमा भवो यश्चक्षयाय जन्मिदः आपोधनेदा जनः स्नानं समर्पयामि स्नानाङ्गशुद्धाचमनीयं समर्पयामि अभिवस्त्राः सुनान्यशविदावधेनो समगा आपूयमानाः अभिचन्द्रावर्तमेनो हिरण्याभिस्वाहा ददिनो देवसोमां वस्त्रैघ्यं समर्पयामि यज्ञोपवीदं परमं पवित्रं प्रजापतीति सहजं परस्तादो आयुष्यमग्निमतिपञ्चशुभ्रं यज्ञोपवीदं परमस्तेजः यज्ञोपवीदार्थे अक्षतां समर्पयामि गन्धद्वारां नित्यमिष्टां करीषिणीम् ईश्वरीकं सर्वभूतानां स्वामियोपक्वये श्रियं दिव्यपरिमलगन्धां धारयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः बालचन्द्राय नमः हेरम्बाय नमः नन्दपूर्वजाय नमः कुमारगुरवे नमः तेजपुत्राय नमः महागणाधिपतये नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि श्रीमन्महागणाधिपतये नमः प्रार्थनापूर्वकनमस्कारां समर्पयामि महागणाधिपतये नमः प्रार्थनापूर्वकनमस्कारां समर्पयामि ओं श्री शनेश्वरग्रहदेवताभ्यो नमः तैलाभिषेकमहं करिष्ये ओं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं त्वं नमामि शनेश्वरं तच्चं योरावृणीमहे घातं यज्ञाय घातं यज्ञपतये दैवीं स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वं जगादवेशजं छिन्नो हस्तद्विपदेः शं चतुष्पदेः ॐ शान्तिः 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 सहस्रशीरुषा पुरुषः सहस्राक्षसहस्रपाद सभूमिं विश्वतो कृत्वा अत्यधिकदशाङ्गुणं पुरुष एवेदकं सर्वं यद्धोतं यश्च भव्यं वृधामृतत्वशेषानः यदन्नेनादिरोहति एतावानस्य महिमा अतोऽध्यायागस्य पूर्वजः पादोऽस्य विश्वाभूतानि विपादस्यामृतं दिवि विपादोद्वा उदयत्पुरुषः पादोऽस्येह भवात् पुनः अतो विश्वं यग्राभतो शासनानसने अपि तस्मात् विराजजायतां विराजो अधिपूरुजः स जातो अत्यरिष्टदाः पश्चात् भूमिमतो पुरः यत्पुरुषेण हविजाः देवा यज्ञवदन्वदां वसन्तो हस्याशीदाद्यं ग्रीष्मयुद्भशरद्दविः सप्तास्यादन्वलिदयः त्रिसप्तसमिदकृताः देवा यद्यज्ञं दन्वानाः अबद्धं पुरुषं वशं त्वं यज्ञं बर्हिषि प्रोक्षन्नो पुरुषं जातमग्रदाः तेन देवा अयदन्ताः साध्याः अमृतेश्च ये तस्माज्जाताः जापयः यत्पुरुषं यददुः अधिधाव्यकल्पयन् मुखङ्गिवस्य गौबाहो गावो लोपादा उच्येते ब्राह्मणोऽस्य मुखमादीदं बाहोराजं जकृतः ओरोदतस्य यद्वैश्यः पद्भ्यां शूद्रो रजायतां चन्द्रमा मनसो जातः चक्षुः सूर्यो रजायतां मुखादिन्द्रस्याग्निस्य प्राणाद्वायुरजायतां नाभ्यां हासीदन्तरिक्षं शीर्ष्णोऽध्यो समवर्ततां पद्भ्यां भौमिर्जितस्तोत्रादो तथा लोकागुम्हकल्पयन् वेदाहमेधं पुरुषं महान्तम् आदित्यवर्णं तपसस्वभारेः सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विवदन्यदास्ते आदावृत्ताद्यवदाजहारां चक्रप्रविद्वां प्रतिदस्रदस्रः त्वमेवं विद्वान् मुदह्यवदीः नान्यपन्ताभयनाय विद्यते यज्ञेन यज्ञमयजं तथैवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्य सन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यसम्बोधपृथिव्यैरदाश्च विश्वकर्मणः समवर्तनादीं तस्य त्वष्टाविद
तद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेधं पुरुषं महान्तम् आदित्यवर्णं तपसः परस्तात् त्वमेवं विद्वानं हृदयः भवति नान्यः पन्था विद्यते जनाय प्रजहिं जनयन्तः देव अग्रे ततब्रुवन् यस्तैवं ब्राह्मणो विद्यात् तस्य देवा असन्वदेः ईर्षदे लक्ष्मीश्ववत्यो अहोरात्रे वाश्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिषानाः अहं मनिषानाः सर्वं मनिषानाः तच्चं योरावृणीमहे धातुं यज्ञपतये दैवीं स्वस्तिरस्तुनः स्वस्तिरमानुषेभ्यः ऊर्ध्वं जगातु वेदितं चिन्नो हस्तद्विपदे शं चतुष्पदे ॐ शान्तिः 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 श्रीगणेश्वरग्रहदेवताभ्यो नमः तैलाभिषेकं समर्पयामि वस्त्रैक्वं समर्पयामि चन्द्रावर्तमेनोहिण्याभ्यस्वाहां नदिनो देव सोमां वस्त्रैक्वं समर्पयामि ॐ श्री शनेश्वराय नमः अष्टोत्तर शतनामपूजां च करिष्ये दीपं वेलिगिंचेसि देवतं जतिज्योतिजः ॐ श्री शनेश्वरग्रहदेवताभ्यो नमः तैलाभिषेकं समर्पयामि वस्त्रैक्वं समर्पयामि अष्टोत्तर शतनामपूजां च करिष्ये चांग्रम गोविंदं दुन्दोहरं कपिलादिवनं विन्दोपो यमृतम् अष्टोत्तर शतनामपूजां च करिष्ये शनिपूजां च कारयेषु शनिध्यानं प्रवक्ष्यामि प्राणपीड उपशान्तये ॐ शनेश्वराय नमः ॐ शान्ताय नमः ॐ सर्वाभीष्टप्रदायिन्ये नमः ॐ शरण्याय नमः ॐ वरेण्याय नमः ॐ सर्वेशाय नमः ॐ सौम्याय नमः ॐ सुरवन्द्याय नमः ॐ सुरलोकविहारिणे नमः ॐ सगनोपविष्टाय नमः ॐ सुन्दराय नमः ॐ घनाय नमः ॐ घनरूपाय नमः ॐ घनाभरणधारिणे नमः ॐ घनसारविलेपाय नमः ॐ गाध्योदाय नमः ॐ मन्दाय नमः ॐ मन्दज्येष्ठाय नमः ॐ महनीयगुणात्मने नमः ॐ मर्त्याभवनपादाय नमः ॐ महेशाय नमः ॐ छायापुत्राय नमः ॐ चिरस्वभावाय नमः ॐ अचञ्चलाय नमः ॐ नीलवर्णाय नमः ॐ नित्याय नमः ॐ नीलाञ्जलिपाय नमः ॐ नीलाम्बरविभूषणाय नमः ॐ निश्चलत्राय नमः ॐ वेदवेद्याय नमः ॐ विधिरूपाय नमः ॐ विरोधारपमाय नमः ॐ वेदस्वभावाय नमः ॐ वज्रदेहाय नमः ॐ वैराग्यदाय नमः ॐ वीतरोगभयाय नमः ॐ विरट्पञ्जरेशाय नमः ॐ रुद्रवाहाय नमः ॐ घोडाय नमः ॐ कूर्मा